अथ 13 सर्गः। विमानात्तु ससङ्क्रम्य प्राकारम् हरियूथपः हनूमान् वेगवानासीद्यथा विद्युद्घनान्तरे सम्परिक्रम्य हनुमान् रावणस्य निवेशनान् अदृष्ट्वा जानकीम् सीतामब्रवीद्वचनम् कपिः भूयिष्ठम् लोलितालङ्का रामस्य चरता प्रियम् न हि पश्यामि वैदेहीम् सीताम् सर्वाङ्गशोभनाम् पल्वलानि तटाकानि सरांसि सरितस्तथा नद्योऽनूपवनान्ताश्च दुर्गाश्च धरणीधराः लोलिता वसुधा सर्वा न च पश्यामि जानकीम् इह सम्पातिना सीता रावणस्य निवेशने आख्याता गृध्रराजेन न च सादृश्यते न किम् नु सीताथ वैदेही मैथिली जनकात्मजा उपतिष्ठेत विवशा रावणेन हृता बलात् क्षिप्रमुत्पततो मन्ये सीतामादाय रक्षसः बिभ्यतो रामबाणानामन्तरा पतिता भवेत् अथवा ह्रियमाणायाः पथि सिद्धनिषेविते मन्ये पतितमार्याया हृदयम् प्रेक्ष्य सागरम् रावणस्योरुवेगेन भुजाभ्याम् पीडितेन च तया मन्ये विशालाक्ष्या त्यक्तम् जीवितमार्यया उपर्युपरि सा नूनम् सागरम् क्रमतस्तदा विचेष्टमाना पतिता समुद्रे जनकात्मजा आहो क्षुद्रेण चानेन रक्षन्ती शीलमात्मनः अबन्धुर्भक्षिता सीता रावणेन तपस्विनी अथवा राक्षसेन्द्रस्य पत्नीभिरसिते क्षणा अदुष्टादुष्टभावाभिर्भक्षिता सा भविष्यति सम्पूर्णचन्द्रप्रतिमम् पद्मपत्रनिभेक्षणम् रामस्य ध्यायति वक्त्रम् पञ्चत्वम् कृपणागता हा रामलक्ष्मणेत्येवम् हायोध्ये चेति मैथिली विलप्य बहुवैदेहीन्यस्तदेहा भविष्यति अथवा निहिता मन्ये रावणस्य निवेशने भृशम् लालप्यते बाला पञ्जरस्थेव सारिका जनकस्य कुले जाता रामपत्नी सुमध्यमा कथमुत्पलपत्राक्षी रावणस्य वशम् व्रजेत् विनष्टा वा प्रणष्टा वा मृता वा जनकात्मजा रामस्य प्रियभार्यस्य न निवेदयितुम् क्षमम् निवेद्यमाने दोषस्यादनिवेदने कथम् नु खलु कर्तव्यम् विषमम् प्रतिभाति मे अस्मिन्नेवम् गते कार्ये प्राप्तकालम् क्षमम् च किम् भवेदिति मतिम् भूयो हनुमान् प्रविचारयन् यदि सीतामदृष्ट्वाहम् वानरेन्द्रपुरीमितः गमिष्यामि ततः को मे पुरुषार्थो भविष्यति ममेदम् लङ्घनम् व्यर्थम् सागरस्य भविष्यति प्रवेशश्चैव लङ्कायाम् राक्षसानाम् च दर्शनम् किम् वा वक्ष्यति सुग्रीवो हरयो वापि सङ्गताः किष्किन्धामनुसम्प्राप्तम् तौ वा दशरथात्मजौ गत्वा तु यदि काकुत्स्थम् वक्ष्यामि परुषम् वचः न दृष्टेति मया सीता ततस्त्यक्ष्यति जीवितम् परुषम् दारुणम् तीक्ष्णम् क्रूरमिन्द्रियतापनम् सीतानिमित्तम् दुर्वाक्यम् श्रुत्वा स न भविष्यति तम् तु कृच्छ्रगतम् दृष्ट्वा पञ्चत्वगतमानसम् भृशानुरक्तमेधावी न भविष्यति लक्ष्मणः विनष्टौ भ्रातरौ श्रुत्वा भरतोऽपि मरिष्यति भरतम् च मृतम् दृष्ट्वा शत्रुघ्नो न भविष्यति पुत्रान् समीक्ष्याथ न भविष्यन्ति मातरः कौसल्या च सुमित्रा च कैकेयी च न संशयः कृतज्ञः सत्यसन्धश्च सुग्रीवः प्लवगाधिपः रामम् तथा गतम् दृष्ट्वा ततस्त्यक्ष्यति जीवितम् दुर्मना व्यथिता दीना निरानन्दा तपस्विनी पीडिता भर्तृशोकेन रुमात्यक्ष्यति जीवितम् वालिजेन तु दुःखेन पीडिता शोककर्षिता
पञ्चत्वमागता राज्ञी तारापि न भविष्यति मातापित्रोर्विनाशेन सुग्रीवव्यसनेन च कुमारोऽप्यङ्गदस्तस्माद्विजहिष्यति जीवितम् भर्तृजेन तु दुःखेन अभिभूतावनौकसः शिरांस्यभिहनिष्यन्ति तलैर्मुष्टिभिरेव च सान्त्वेनानुप्रदानेन मानेन च यशस्विना लालिताः कपिनाथेन प्राणांस्त्यक्ष्यन्ति वानराः न वनेषु न शैलेषु न निरोधेषु वा पुनः क्रीडामनुभविष्यन्ति समेत्य कपिकुञ्जराः सपुत्रदाराः सामात्या भर्तृव्यसनपीडिताः शैलाग्रेभ्यः पतिष्यन्ति समेषु विषमेषु च विषमुद्बन्धनम् वापि प्रवेशम् ज्वलनस्य वा उपवासमथो शस्त्रम् प्रचरिष्यन्ति वानराः घोरमारोदनम् मन्ये गते मयि भविष्यति इक्ष्वाकुकुलनाशश्च नाशश्चैव वनौकसा सोऽहम् नैव गमिष्यामि किष्किन्धाम् नगरीमितः न हि शक्ष्याम्यहम् द्रष्टुम् सुग्रीवम् मैथिलीम् विना मय्यगच्छति चेहस्थे धर्मात्मानौ महारथौ आशयातौ धरिष्येते वानराश्च तरस्विनः हस्तादानो मुखादानो नियतो वृक्षमूलिकः वानप्रस्थो भविष्यामि ह्यदृष्ट्वा जनकात्मजा सागरानूपजे देशे बहुमूलफलोदके चितिम् कृत्वा प्रवेक्ष्यामि समिद्धमरणीसुतम् उपविष्टस्य वासं यग्लिङ्गिनम् साधयिष्यतः शरीरम् भक्षयिष्यन्ति वायसाश्वापदानि च इदमप्युषिभिर्दृष्टम् निर्याणमिति मे मतिः सम्यगापः प्रवेक्ष्यामि न चेत् पश्यामि जानकीम् सुजातमूला सुभगा कीर्तिमाला यशस्विनी प्रभग्ना चिररात्राय मम सीतामपश्यतः तापसो वा भविष्यामि नियतो वृक्षमूलिकः नेतः प्रतिगमिष्यामि तामदृष्ट्वासिते क्षणा यदि तु प्रतिगच्छामि सीतामनधिगम्यता अङ्गदः सहितः सर्वैर्वानरैर्न भविष्यति विनाशे बहवो दोषा जीवन् प्राप्नोति भद्रकम् तस्मात् प्राणान् धरिष्यामि ध्रुवो जीवति सङ्गमः एवम् बहुविधम् दुःखम् मनसा धारयन् बहु नाध्यगच्छत्तदापारम् शोकस्य कपिकुञ्जरः ततो विक्रममासाद्य धैर्यवान् कपिकुञ्जरः रावणम् वा वधिष्यामि दशग्रीवम् महाबलम् काममस्तु हृता सीता प्रत्याचीर्णम् भविष्यति अथ वैनम् समुत्क्षिप्य उपर्युपरि सागरम् रामायोपहरिष्यामि पशुम् पशुपतेरिव इति चिन्ता समापन्नः सीतामनधिगम्यता ध्यानशोकपरीतात्मा चिन्तयामास वानरः यावत् सीतान्न पश्यामि रामपत्नीम् यशस्विनीम् तावदेताम् पुरीम् लङ्काम् विचिनोमि पुनः पुनः सम्पाति वचनाच्चापि रामम् यद्यानयाम्यहम् अपश्यन् राघवो भार्याम् निर्दहेत् सर्ववानरान् इहैव नियताहारो वत्स्यामि नियतेन्द्रियः न मत्कृते विनश्येयुः सर्वे ते नरवानराः अशोकवनिका चापि महतीयम् महाद्रुमा इमामधिगमिष्यामि न हीयम् विचिता मया वसून् रुद्रांस्तथादित्यानश्विनौ मरुतोऽपि च नमस्कृत्वा गमिष्यामि रक्षसाम् शोकवर्धनः जित्वा तु राक्षसाम् देवीमिक्ष्वाकुकुलनन्दिनीम् सम्प्रदास्यामि रामाय सिद्धीमिव तपस्विने समुहूर्तमिव ध्यात्वा चिन्ता विग्रथितेन्द्रियः उदतिष्ठन्महाबाहुर्हनूमान् मारुतात्मजः नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः
स तेभ्यस्तु नमस्कृत्वा सुग्रीवाय च मारुतिः दिशः सर्वाः समालोक्य सोऽशोकवनिकाम् प्रति स गत्वा मनसा पूर्वमशोकवनिकाम् शुभाम् उत्तरम् चिन्तयामास वानरो मारुतात्मजः ध्रुवम् तु रक्षो बहुला भविष्यति वनाकुला अशोकवनिका पुण्या सर्वसंस्कारसंस्कृता रक्षिणश्चात्र विहिता नूनम् रक्षन्ति पादपान् भगवानपि विश्वात्मा नातिक्षोभम् प्रवायति संक्षिप्तोऽयम् मयात्मा च रामार्थे रावणस्य च सिद्धिम् दिशन्तु मे सर्वे देवाः सर्षिगणास्त्विह ब्रह्मा स्वयम्भूर्भगवान् देवाश्चैव तपस्विनः सिद्धिमग्निश्च वायुश्च पुरुहूतश्च वज्रभृत् वरुणः पाशहस्तश्च सोमादित्यौ तथैव च अश्विनौ च महात्मानौ मरुतः सर्व एव च सिद्धिम् सर्वाणि भूतानि भूतानाम् चैव यः प्रभुः दास्यन्ति मम ये चान्येऽप्यदृष्टाः पथि गोचराः तदुन्नसम् पाण्डुरदन्तमव्रणम् शुचिस्मितम् पद्मपलाशलोचनम् द्रक्ष्ये तदार्यावदनम् कदान्वहम् प्रसन्नताराधिपतुल्यवर्चसम् क्षुद्रेण हीनेन नृशंसमूर्तिना सुदारुणालङ्कृतवेषधारिणा बलाभिभूता ह्यबला तपस्विनी कथम् नु मे दृष्टिपथेऽद्य सा भवेत् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 13 सर्गः।